भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा वयं परितापस्य विषये अयं यत् दीर्घ त्रिंशत् दिनात् परं वयं गणधारणात् अनन्तरं राज्यसर्वकारं निवेदनं कृतवान् यत् सप्तवर्षात् आभ्यन्तरं सप्तवर्षात् अनन्तरं संस्कृतशिक्षकं नियुक्तिं कृतवान्, परन्तु परितापस्य विषय सर्वकारं सर्वज्ञात्वापि अस्माकं संस्कृतभाषा प्रति अवहेलां कृतवान्। अत्यन्त दुःखेन वक्तुम् इच्छामि यत् वयं गणधारणा दशदिनात् गणधारणा अनन्तरं एवं त्रिंशत् दिन गणधारणा अनन्तरम् अत्र सर्वकारं प्रति निवेदनं कृतवान्, परन्तु सर्वकारपक्षतः किञ्चित् मात्रमपि अस्माकं प्रति दयाभावः न आसीत्। एतदर्थं वयं निवेदनं करिष्यामः राज्यसर्वकारं प्रति, संस्कृतस्य सुरक्षा न केवलं भारतवर्षेषु अपि तु समग्रविश्वे संस्कृतभाषा प्रति सर्वे जनाः आदरं परिपोषणं कुर्वन्ति, परन्तु राज्यसर्वकारं यत् अवहेलां प्रदर्शयति तत् अत्यन्तं दुःखस्य परितापस्य विषयः। तदर्थं संस्कृतसङ्घं सर्वकारं प्रति निवेदनं करोति यत् कि अस्माकं दुःखं संस्कृतभाषा प्रति मर्यादां प्रददातु, संस्कृतस्य सुरक्षार्थं सर्वदा यत्नवान् भवतु इति विरमामि। धन्यवादः।